सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम्। आगच्छ देव देवेश तेजोराशे जगत्पते क्रियमाणां मया पूजां गृहाण सुरसत्तमा। आवाहयामि देव त्वां वसुदेव कुलोद्भवं प्रतिमायां सुवर्णादि निर्मितायां यथाविधि। कृष्णं च बलभद्रं च वसुदेवं च देवकीं नन्दगोपं यशोदां च सुभद्रां तत्र पूजयेत्। आत्मा देवानां भुवनस्य गर्भो यथावशं चरति देवेशः। घोषा इदस्य षण्विरेण रूपं तस्मै वाताय हविषा विधेम। ॐ श्री क्लीं कृष्णाय नमः। सपरिवारं श्रीबालकृष्णम् आवाहयामि।